राधे राधे। दैविक संस्कृतम यूट्यूब चैनल मध्ये भवतां सर्वेषां हार्दं स्वागतं बहरामि। अद्य वयं उन्धानं गजदर्शनम् इति लघुकथां श्रुण्मः। अंधानं गजदर्शनम् कस्मिंश्चिद् अधिष्ठाने त्रयः अंधाः बालकाः प्रतिवसन्ति स्म। एकदा ते पोथी भ्रमन्ति स्म। सहसा तत्र एकः गजः आगतः। पोथीनराः उच्चैः कोलाहलं कृतवन्तः। तदा प्रथमः अंधबालकः गजस्य पादं स्पृष्ट्वा अवदत्, अहो गजः स्तम्भसदृशः। द्वितीयः अंधः बालकः गजस्य कर्णं स्पृशति स्म। सः अवदत्, गजः शूर्प इव। तृतीयः अंधबालकः गजं निकोषा आगत्वा तस्य पुच्छं स्पृष्ट अवदत्, गजः रज्जुसदृशः। एवं ते गजस्य अपराणि अंगानि पृथक् पृथक् स्पृष्ट्वा वदन्ति स्म, गजः एवं विदः इति। त्वां दृष्ट्वा हस्तिचालकः अवदत्, भो बालकः इयं किञ्चित् स्वत्वं किञ्चित् मिथ्वा च वदथ। दृष्टिशक्तेः अभावात् कोऽपि गजस्य यथार्थं रूपं न जानाति। प्रत्येकः गजस्य एकैकशः अङ्गं स्पृष्ट्वा एवं विधं वदति, खलु सर्वाणि अङ्गानि मिलित्वा गजस्य सरूपं भवति। यथार्थं ज्ञानं विना कोऽपि वस्तूनां स्वरूपं ज्ञातुं न समर्थः। अतः शिक्षार्जनं कुरु। ज्ञानं लब्धा मनुष्या जडतानं मोचयन्ति, ते ज्ञानेन तमसं दूरीभूतं कृत्वा आलोकस्य जगति उत्तीर्णः भवन्ति। नीतिवाक्यः ज्ञानं हि महतं धनं। धन्यवादः। राधे राधे।